ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे अस्माभिः तदेव अकथितञ्च इति सूत्रविषये पठितं। तत्र अस्य सूत्रस्य उदाहरणानि अस्माभिः कानिचन दृष्टानि। तत्र दुह्याच् पचदण्डरुध इत्यादि यत् तत्र श्लोकवार्तिकमाध्यमेन सङ्कलनं कृतं वर्तते। तत्रैव अग्रे उदाहरणानि अस्माभिः दृष्टानि। तत्र गतपाठे विशिष्य तावत् गाम्दोग्धिपयः इति उदाहरणानन्तरम् उद्ग्रन्थस्थाः ये विचाराः अस्माभिः विगतपाठे दृष्टाः तत्सम्बद्धाः एव केचन विचाराः गतपाठे अपि अस्माभिः चर्चिताः। तदनन्तरं तत्र याचधातोः सम्बद्धम् उदाहरणं याचधातुना सम्बद्धम् उदाहरणम् अविनीतं विनयं याचते इति दृष्टम्। ततः पूर्वं तत्र बलिं वसुधां याचते इत्यपि दृष्टं। तदनन्तरम् अविनीतं विनयं याचते। तत्र अपादानत्वस्य अविवक्षायां कर्मत्वम् अकथितञ्च इत्यनेन विहितम्। एवमेव तण्डुलैः ओदनं पचति इत्यत्र तण्डुलानां करणत्वस्य अविवक्षायां कर्मत्वम् अत्र विहितं। तण्डुलान् ओदनं पचति इति उदाहरणं तत्र दृष्टं। ततः गर्गेभ्यः शतं दण्डयति इत्यत्रापि अपादानस्य अविवक्षायां कर्मत्वे सति गर्गान् शतं दण्डयति इति उदाहरणं दृष्टं। ततः व्रजम् अवरुणद्धिगाम् इत्यत्र व्रजम् इत्यस्य अधिकरणत्वस्य अविवक्षायां तस्य कर्मत्वम् अत्र दृष्टम्। एवञ्च तत्र माणवकं पन्थानं पृच्छति अत्रापि अपादानम् अविवक्षितम् अभूत् तस्य कर्मत्वञ्च सञ्जातं। वृक्षम् अवचिनोति फलानि अत्रापि वृक्षस्य अपादानत्वम् अविवक्षितम् अभूत् तस्य कर्मत्वञ्च कृतं। माणवकं धर्मं ब्रूते शास्ति वा इत्यत्र माणवकः यः वर्तते तस्य सम्प्रदानत्वं भवति तद् अविवक्षितम् अतः तस्य कर्मत्वम् अत्र कथितञ्च इत्यनेन जायते। अतः तत्र माणवकम् इति माणवकं धर्मं ब्रूते इति एकं वाक्यं, माणवकं धर्मं शास्ति इति च अपरं वाक्यं। ब्रूशासु इति अनयोः धात्वोः विषये अत्र अविवक्षितं कर्म अविवक्षितत्वात् कर्म अत्र अकथितं कर्म अत्र सम्पन्नं भवति। ततश्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अस्माभिः इत्थं पठिताः। माणवकं धर्मं ब्रूते शास्ति वेति। ततः उक्तं बोधनानुकूलव्यापारः चोदनालक्षणोऽर्थो धर्मः
इत्यादिशब्दप्रयोगात्मको ब्रूयोरर्थः। एवं खलु। तदनन्तरं माणवकाय धर्मं बोधयति इत्यर्थः। व्यापारप्रयोज्यबोधनविषयत्वात् धर्मः प्रधानकर्म। बोधविषयेण कर्मणा अभिप्रेयमाणत्वान् माणवकः सम्प्रदानम् इति तत्र पठितम्। नैव अग्रे अपि एका पङ्क्तिः पठिता इतोपि अग्रे। तस्य सम्प्रदानत्वम् उपेक्ष्य धर्मद्वारा बोधाश्रयत्वात् कर्मत्वविवक्षायां द्वितीया इति तत्र उक्तम्। अत्रैव द्वित्राः पङ्क्तयः नाम अस्मिन्नेव विचारे अस्माभिः इतोपि पठनीयाः वर्तन्ते। एतावत्पर्यन्तम् अस्माभिः गते पाठे पठितम्। अयञ्च अष्टमः पाठः कारकप्रकरणस्य अस्माकं क्रमे सम्पन्नः। अधुना तावत् अस्माकं क्रमे नवमः पाठः कारकप्रकरणस्य अस्य आरब्धो भवति। तत्र आदौ तावत् वयं व्याख्यानमनुसरामः, अग्रे च गच्छामः। कथयति अग्रे व्याख्याता धर्मविषयकं माणवकसम्बन्धिनं बोधं जनयति इत्यर्थः तु प्राञ्चः। इत्यर्थः इति तु प्राञ्चः नाम सः धर्मविषयकं माणवकसम्बन्धिनं बोधम् अत्र जनयति। नाम अत्र सम्बन्धं पुरस्कृत्य बोधप्रकारः प्राचीनानां मते अत्र सर्वत्र वर्तते। अतः सर्वत्र उदाहरणान्ते विशेषेण व्याख्याता एतदत्र कथयन्नस्ति। अस्तु। तदनन्तरम् अग्रे कथयति शासेस्तु कुरु इत्यादिविधिघटितशब्दप्रयोगरूपः बोधनानुकूलव्यापारः इतरत् प्राणिवत् इतरत् प्राग्वत्। नाम वस्तुतः अत्र अयमर्थः बोद्धव्यः इति कथयति। धर्मं कुरु शास् इति धातुः इति विधिघटितशब्दप्रयोगरूपः। एवं खलु। नाम इति विधिना घटितः यः शब्दप्रयोगरूपः अथवा विधिना घटितः यः शब्दः तस्य शब्दस्य प्रयोगरूपं बोधनं तज्जनकः व्यापारः नाम अनुकूलः नाम जनकः उत्पादयिता व्यापारः अर्थात् क्रिया इति अर्थः अत्र शास् धातोः भवति। यतोहि पूर्वमेव उक्तं वर्तते धातोः फलं व्यापारश्च इति अर्थद्वयम्। इतरत् प्राग्वत्। इतरत् नाम तत्र अन्यद् यद्वाक्यं वर्तते माणवकं धर्मं ब्रूते तद् इतरत् यद्वाक्यम् अत्र सम्भवति तत् प्राग्वत् इति कथयितुम् इच्छति व्याख्याता इति चिन्तयामि। अस्तु। वस्तुतः ब्रूधातुः आदौ प्रयुक्तः अस्ति मूले, शास् धातुः पश्चात् प्रयुक्तः वर्तते। अस्तु। कथयति शतं जयति देवदत्तमिति। एवम् इदानीम् अग्रिमः धातुः कारिकायां जि इति धातुः भवति। एवं खलु। दुह्याच् पचदण्डरुधप्रच्छिचिब्रूषासि जि किम् उदाह्रियते तत्र मूले शतं जयति देवदत्तम् इति। एवं खलु। अत्रापि देवदत्तस्य अपादानत्वं भवति। तस्य अपादानत्वस्य विवक्षायाम् अकथितं च इत्यनेन अविवक्षितस्य अपादानस्य कर्मत्वं सम्पद्यते, तत् कर्म भवति। अतः तत्र द्वितीया आयाति, द्वितीया लभ्यते। कथयति जि अभिभवे। एवं खलु। ग्रहणानुकूलताडनादिव्यापारः जयतेरर्थः इति। वानवः
इति अस्ति। ग्रहणानुकूलताडनादिव्यापारः ग्रहणजनकः ताडनादि नाम तस्य ताडनादिकं कृत्वा तं नाम देवदत्तं जयति नाम तस्मात् शतं जयति कस्मात् देवदत्तात् इति एवं खलु कथयति गर्गान् शतं दण्डयति वत् इतिवत् व्याख्येयं तद्वत् अत्रापि व्याख्या भवति नाम अत्र तदेव देवदत्तस्य अपादानत्वम् अस्ति तावदेव तस्य कर्मत्वं सम्पद्यते समीचीनम् इदानीम् अग्रे धातुः भवति मथ खलु मन्थविलोडने इति अतः तस्य उदाहरणं प्रति इङ्गितं करोति व्याख्याता सुधां क्षीरनिधिं मथ्नाति इति सुधां क्षीरनिधिं मथ्नाति एवं खलु तत्र नाम प्रधानं कर्म प्रकृते सुधा वा क्षीरनिधिः वा इति द्रष्टव्यं वर्तते एवं खलु प्रकृते प्रधानं कर्म क्षीरनिधिः गौणं कर्म सुधा तच्च वस्तुतः सम्प्रदानं भवति सुधा यै क्षीरनिधिं मथ्नाति एवं खलु सुधा अर्थात् अमृतं नाम अमृताय सुधा यै सुधा प्राप्तव्या इति कृत्वा क्षीरनिधिं मथ्नाति एवं खलु किं मथ्नाति अथवा कः मथ्नाति इति चेत् देवासुरसमूहः मथ्नाति बहुवचने वक्तव्यं चेत् देवासुराः सुधां क्षीरनिधिं मथ्नन्ति एवं खलु परन्तु अत्र एकवचनेन प्रयुक्तं दृश्यते मूले सम्यक् तर्हि सुधायाः सम्प्रदानत्वस्य अविवक्षायाम् एतेन सूत्रेण कर्मत्वं विधीयते अतः सुधां क्षीरनिधिं मथ्नाति इति उदाहरणं भवति इति सामान्येन सरलतया च उक्तम् अधुना व्याख्याता कथं वदन्नस्ति इति पश्यामः कथयति मन्थविलोडने विलोडनार्थकः धातुः मन्थ इति भवति ततः कथयति द्रवद्रव्यगतसारोद्भवनानुकूल मन्थानदण्डभ्रमजनितसंक्षोभात्मक आस्फारनपर्यायो व्यापारः मन्थेरर्थः किमपि नास्ति अस्य अर्थः सरलतया यदि कथनीयः तदेव यदा मन्थनदण्डं सञ्चाल्य वयं क्षीरे तत्र चालयामः तदा नवनीतं लभ्यते तत्र नवनीतप्राप्तिक्रिया या वर्तते तस्य दण्डचालनक्रिया या वर्तते सा मन्थनम् इति उच्यते सः तादृशक्रिया मन्थधातोः अर्थः इति भावः कथं पश्यन्तु विशिष्टया भाषया उक्तवान् द्रवद्रव्यगतसारोद्भवनानुकूलः नाम द्रवं रूपं यद्द्रव्यं तद्गतः यः सारः सारोद्भवनानुकूलः नाम ततः उद्भवः भवतु तस्य उद्भवस्य अनुकूलः नाम जनकः व्यापारः इत्यत्र अन्वयः जनकः व्यापारः अर्थात् क्रिया कथयति मन्थानदण्ड नाम मन्थानदण्डः यः वर्तते यत्र रज्जुबन्धनं कृत्वा तस्य सञ्चालनं क्रियते भ्रमेण जनितं संक्षोभात्मकं नाम तत्र संक्षोभविशेषः जायते तस्य क्रियाविशेषः आस्फालनपर्यायः एकप्रकारेण आस्फालनं तत्र भवति आस्फालनं नाम तत्र प्रागल्भ्यविशेषः अथवा तस्य तदेव पुनः पुनः एकेन क्रमेण गमनं पुनः अपरेण गमनेन प्रतिगमनं
रज्ज्वाः अपि च रज्जोः अपि च दण्डस्य क्रियाविशेषः। यद्यपि आस्फालनशब्दस्य बहवः अर्थाः वर्तन्ते, किन्तु अत्र तत्सम्बद्धः एव कश्चन अर्थः द्रष्टव्यः। व्यापारः मन्थेरर्थः, नाम मन्थधातोः अयमर्थो भवति इति कथयति। क्षीरोदधेः सकाशात् सुधां मन्थाननदण्डभ्रमणेन उद्भावयति इत्यर्थः। तथा नास्ति। एषः सुधां प्रधानकर्मत्वेन स्वीकरोति। गौणं कर्म तु क्षीरोदधिः वर्तते। अतः मया पूर्वं यदुक्तं तद् किञ्चित् परिष्करणीयम्, अथवा तथापि तादृशविवक्षा चेत् तथापि शक्यते, न शक्यते इति नोच्यते। तदेव कथयति। क्षीरोदधेः सकाशात् सुधां मन्थानदण्डभ्रमणेन उद्भावयति इत्यर्थः। एवं कथयति। व्यापारप्रयोज्योद्भवाश्रयत्वात् सुधा प्रधानकर्म। एवं खलु। सुधा अत्र प्रधानकर्म भवति। क्षीरोदधिस्तु उद्भवं प्रति अपादानम्। उद्भवं प्रति अपादानत्वं तस्य वर्तते। अतः अपादानत्वविवक्षायां तस्य कर्मत्वं भवति इति व्याख्यातुः मतम्। अतः प्रकृते वस्तुतः अपादानत्वे सति नाम अपादानस्य विवक्षायां सुधां क्षीरनिधेः मथ्नाति इति वक्तव्यम्। अन्यथा सुधां क्षीरनिधिं मथ्नाति यदि अविवक्षा तर्हि। पूर्वं तु मया किमुक्तं, सुधा सम्प्रदानरूपा क्षीरनिधिः अत्र वस्तुतः कर्म एव इति भावः। तत्र एवं तथापि भवितुमर्हति, तद् विवक्षाधीनम् इति चिन्तयामः। अस्तु, कथयति अग्रे। तस्य अपादानत्वम् उपेक्ष्य सुधाद्वारा उद्भवाश्रयत्वात् कर्मत्वविवक्षायां द्वितीया। एवं खलु, तदुक्तमेव। अग्रे कथयति। सुधाश्रयं क्षीरोदधिसम्बन्धिनम् उद्भवं करोति इत्यर्थः इति तु प्राचीनः। ते मतं, ते अत्र सम्बन्धं पुरस्कृत्य मतम् अर्थं गृह्णन्ति इति भावः। एवं खलु। तर्हि प्रकृते मन्थधातोः विषये अपि उक्तम्। इदानीं तत्र दुह्या च पजदण्डरुद्धः प्रच्छचि ब्रूषा सज्जी मथ मुष एवं खलु। मुषधातुः वर्तते। तत्र उदाहरति। देवदत्तं शतं मुष्णातीति इत्यस्ति खलु मूले। देवदत्तं शतं मुष्णाति। तत्र मुष धातुः स्तेयार्थे भवति। यज्ञदत्तः देवदत्तं शतं मुष्णाति। एवं खलु। अत्रापि देवदत्तः यः वर्तते सः अपादानरूपः वस्तुतः, तस्य अपादानत्वं वर्तते। अतः देवदत्तात् शतं मुष्णाति इति वस्तुतः वक्तव्यं, परन्तु देवदत्तस्य अपादानत्वेन अविवक्षा जाता, अतः तस्य तत्र अकथितञ्च इत्यनेन कर्मत्वं भवति। एवं खलु। अतः देवदत्तं शतं मुष्णाति। अत्र शतम् इति प्रधानं कर्म भवति, देवदत्तस्तु गौणकर्मत्वं प्राप्नोति। एवं खलु। अग्रे कथयति। अपश्यति देवदत्ते तदीयं सुवर्णशतं तस्मात् अपनीय आदत्ते इत्यर्थः। एवं खलु। नाम देवदत्तः न पश्यन्नस्ति, तथापि तस्य सुवर्णशतं, तस्मात् अपनीय नाम चौर्यकर्म एवमेव खलु भवति। आदत्ते अर्थात् स्वीकरोति। अग्रे मुषधातोः अर्थं चौर्यार्थः भवति खलु। चौर्यकरणम् अर्थः भवति मुषधातोः। तदेव विशिष्टया शैल्या कथयन्नस्ति। कथयति। परस्वामिद्रव्यस्य स्वामिनः सकाशात्
अपनीयात् अपनीय आदानानुकूलः अपनीय एवम् आदानानुकूलः आदानजनकः नाम स्वीकारजनकः स्वाम्यज्ञातः स्वामिना अज्ञातः स्वामिना सह व्यापारः अथवा सा क्रिया नैव ज्ञायते निशासञ्चारभित्तिछिद्रकरणादिरूपव्यापारः मुषेः अर्थः एवं खलु निशासञ्चारः नाम निशायां सञ्चारं कृत्वा भित्तिछिद्रकरणम् एवं खलु आदिशब्देन सः सर्वोऽपि गतिविधिः अत्र ग्राह्यः यत् चौरकर्मणि क्रियते चौरकर्मणि इदमपि क्रियते खलु भित्तौ छिद्रं क्रियते छिद्रं कृत्वा गृहे प्रविश्यते ततः परं चौर्यं क्रियते एतादृशः व्यापारः नाम एतादृशी क्रिया मोषधातोः अर्थः भवति इति भावः कथयति अग्रे व्यापारप्रयोज्य अपनयनपूर्वकात् आदानाश्रयत्वात् शतं प्रधानकर्म शतम् इत्यस्य प्रधानक्रमत्वं भवति सम्यक् अग्रे कथयति अपनयन अवधित्वात् देवदत्तः अपादानं यस्मात् अपनयनं भवति सः देवदत्तः एवं खलु कथयति अपादानत्वम् अनादृत्य नाम तस्य विवक्षा न क्रियते अपनीय आदेयद्रव्यस्वामितया देवदत्तस्य अपनीय आदानाश्रयत्वात् कर्मत्वविवक्षायां द्वितीया किमपि नास्ति तस्य अपादानत्वेन अविवक्षा कृता अतः तस्य कर्मत्वम् अकथितं च इत्यनेन सम्पद्यते तावदेव अग्रे शतकर्मकं प्राचीनानां मध्ये कथं बोधः जायते शतकर्मकं देवदत्तसम्बन्धि अपनीय आदानं करोति इति तु प्राञ्चः प्राचीनाः अत्र एवं बोधयन्ति अर्थं वाक्यस्य आम् तर्हि कारिकायाः पादे प्रथमायां पङ्क्तौ परिगणिताः ये 12 धातवः तत्सम्बन्धीनि उदाहरणानि सर्वाणि अपि दृष्टानि इदानीं तत्र उक्तं खलु नाम इतोपि अन्ये 4 धातवः तत्र वर्तन्ते तथा स्यान्नि हृकृषवहाम् इत्युक्तं खलु कर्मयुक् स्यात् कथितं तथा स्यान्नि हृकृषवः इति एवं किल अतः तत्र कथयति ग्रामम् अजां नयति एकेन वाक्येन एव वस्तुतः सर्वाणि अपि उदाहरणानि अर्थात् 4 ये धातवः अत्र वर्तन्ते तद् धातुसम्बद्धानि सर्वाणि अपि उदाहरणानि अत्र कथयन्नस्ति कथयति ग्रामे अजां प्रापयति इत्यर्थः मूले पश्यन्तु तत्र ग्रामम् अजान् नयति हरति कर्षति वहति वा नी धातोः नयति हृ धातोः हरति कृष धातोः कर्षति वह धातोः वहति अथ 4 वाक्यानि सम्पद्यन्ते अत्र ग्रामम् अजां नयति ग्रामम् अजां हरति ग्रामम् अजां कर्षति ग्रामम् अजां वहति एवं खलु अतः प्रकृते ग्रामः वस्तुतः अधिकरणभूतः तस्य अधिकरणत्वम् अनादृत्य अर्थात् अविवक्षितीकृत्य कर्मत्वम् अकथितं च इत्यनेन सूत्रेण सम्पन्नं भवति इति भावः समीचीनम् तर्हि तत्र कथयति व्याख्याता कथयति सरलतया मया उक्तम् इदानीं व्याख्यातुः भाषया पश्यामः
व्याख्याता सम्यक् पाण्डित्यं प्रदर्शयन् अस्ति तथा न एतेन अस्माकमपि अभ्यासः भवति परन्तु मया सर्वत्र सरलतया कथयितुं यत्नः अपि आदौ एव क्रियमाणः वर्तते कारकेषु तथैव अग्रे अग्रेपि भविष्यति यत् व्याख्याता इतोपि सरलतया कथयितुं यदि गच्छेत् तर्हि अस्माकं पाठध्वनिवदेव महान् विस्तारः तस्यापि स्यात् अस्तु आम् किं कथयति ग्रामे अजां प्रापयति इत्यर्थः ग्रामे क्वचित् स्थलविशेषः गृहविशेषः तत्र प्रापयति इति भावः एवं खलु कथयति अणीयप्रापणे कथयति देशान्तरसंयोगानुकूलः चलनगमनपर्यायः व्यापारः प्राप्तिः अयम् अणीय इति धातोः अर्थः भवति न तु देशान्तरसंयोगमात्रमेव अत्र अणीय इति धातोः अर्थः नास्ति तत्र संयोगजनकः चलनगमनपर्यायः तत्र चलनं स्यात् गमनं स्यात् तदा एव अणीयधातोः प्राप्त्यर्थः सङ्गच्छते कथयति चलनेन संयोगे जाते अजाग्रामं गता अर्थात् प्राप्ता इत्येव दर्शनात् एवमेव अत एव अजा प्राप्नोति खलु ग्रामं कथयति तादृशप्राप्त्यनुकूलः अनुकूलः नाम जनकः इति अर्थः सर्वत्र अवगन्तव्यः इति मया उक्तं खलु प्रतिबन्धपूर्वकयोग्यमार्गसंयोजनादिरूपव्यापारः नीधातोः अर्थः पश्यन्तु दण्डोद्यमन दण्डेन तस्याः नियन्त्रणं मार्गान्तरगतिप्रतिबन्धकपूर्वक अर्थात् मार्गान्तरं न प्रविशेत अज सम्यक् यत्र मार्गे गन्तव्यं तत्रैव गच्छेत् योग्यमार्गसंयोजनादि योग्यमार्गे एव तस्याः गमनं भवतु इति कृत्वा योग्यमार्गे एव संयोज्यते सा अजा इत्यादि रूपव्यापारः नीधातोः अर्थः इति विशिष्टया शैल्या कथयन् अस्ति न्यायशैली एषा अस्तु अग्रे उच्यते एतादृशव्यापारप्रयोज्य ग्रामसंयोगतदनुकूलगमनोभयाश्रयत्वात् अजा प्रधानकर्म अजां नयति एवं खलु अजायाः प्रधानकर्मत्वं भवति कथं भवति इति अत्र उक्तम् अग्रे कथयति तादृशाजाधारत्वात् ग्रामः अधिकरणं तथा प्रधानकर्म प्रधानकर्मणः आधारभूतः यः ग्रामः सः ग्रामः अधिकरणं भवति सम्यक् कथयति अधिकरणत्वम् अनादृत्य कः प्रयोक्ता ग्रामस्यापि तथाविधसंयोगाश्रयत्वात् कर्मत्वविवक्षायां द्वितीया नाम प्रयोक्ता अधिकरणत्वम् अनादृत्य तत्र कर्मत्वात् द्वितीयां प्रयोक्तुं शक्नोति तावदेव अन्या विभक्तिः न अतः ग्रामम् अजान्नयति इति अवगन्तव्यम् अग्रे कथयति अजाकर्मकं ग्रामसम्बन्धिनयनम् इत्यर्थः तु प्राचीनाः ते एवम् अर्थम् अत्र कथयन्ति एवं खलु अग्रे कथयति एवमेव ग्रामम् अजां हरति कर्षति वहति इत्यपि व्याख्येयम् ग्रामे अजां हरति तस्य हरणं करोति ग्रामे अजां कर्षणं करोति आगच्छ सा न आगच्छन्ती अस्ति तथापि कण्ठे रज्जुं संस्थाप्य कर्षति ततः वहति अस्तु नागच्छन्ती अस्ति यदि तर्हि उत्थाप्य एव नयति कदाचित् यद्यपि वः प्रापणे इत्येव तस्यापि अर्थः भवति भारं वहति इत्यादिषु यथा उत्थापनार्थः अस्माभिः बुध्यते तद्वत् अत्रापि सम्भवति सन्देहो नास्ति अजा तथा महती भारवती नास्ति सौकर्येण नागच्छन्ती अस्ति इतस्ततः धावन्ती अस्ति इति कृत्वा उत्थाप्य एव नयति
एवमपि तत्र समन्वयनं कर्तुं शक्यते। कथयति व्याख्याता, तत्र देशान्तरसंयोगानुकूलम् अजाचलनं वाहकद्वारकम्, अजायाः चलनं वाहकद्वारा भवति इति भावः। वाहकः द्वारं वाहकः द्वारं यस्य तद् वाहकद्वारकं तत् किम् अजाचलनम्, अर्थात् वाहकमाध्यमेन तद् अजाचलनं भवति इति कथयति। तादृशचलनानुकूलव्यापारः स्कन्धग्रहणादिरूपः हरतेरर्थः, ह्रियहरणे इति धातोः विषये कथयति। रज्जुबन्धादिना बलाच्चालनं कृषेरर्थः, तदेव कर्षणं क्रियते बलपूर्वकं। शकटाद्यारोपण आदिरूपदेशान्तरसंयोगानुकूलप्राप्त्यनुकूलो वहेरर्थः इति विशेषः। एवं वः धातोः अर्थः नाम सर्वस्यापि धातोः तत्र विशिष्टया भाषया अर्थाः उक्ताः। सामान्येन वयम् एतेषां धातूनाम् अर्थान् वयमपि जानीमः, यतोहि एतान् धातून् सामान्येन वयमपि व्यवहारे प्रयुञ्ज्महे। विशिष्टया शास्त्रीयया शैल्या कथं वक्तव्यमिति अत्र किञ्चित् द्रष्टुं शक्यते तावदेव। तर्हि ये 16 धातवः द्विकर्मकाः अत्र परिगणिताः, तेषां सर्वेषामपि उदाहरणानि अस्माभिः दृष्टानि। इदानीम् इतोपि केचन विशेषाः अत्र द्रष्टव्याः वर्तन्ते। तत्र कथयति व्याख्याता, अर्थनिबन्धनेयं संज्ञेति। एवं खलु मूले उक्तं खलु, अर्थनिबन्धनेयं संज्ञा, इयं संज्ञा अर्थनिबन्धना वर्तते इत्युच्यते। एवं खलु, तत्र इतः प्राग् वयं व्याख्यायां प्रविशेम, ततः पूर्वमेव सामान्यतया सरलतया कथयामि। नाम एषा संज्ञा, नाम अकथितमपि कर्म भवति इति सूत्रेण कर्मसंज्ञा या उच्यमाना वर्तते 16 धातून् आदाय, सैषा संज्ञा अर्थनिबन्धना वर्तते। अर्थाश्रितम् अर्थानुगुणम् एषा संज्ञा भवति। अर्थात् ये धातवः अत्र 16 पठिताः कारिकामाध्यमेन, एवं खलु, एतैः 16 धातुभिः योगे सत्येव अविवक्षितं कारकं कर्म सम्पद्यते इति न, परन्तु एते धातवः अत्र ये 16 सन्ति, एतेषां धातूनां ये अर्थाः वर्तन्ते, एते एव अर्थाः यदि धातुपाठे विद्यमानानाम् अन्येषामपि धातूनां वर्तन्ते, ये धातवः अत्र न परिगणिताः वर्तन्ते, तैः धातुभिः योगे सत्यपि, अथवा तेषां धातूनां योगे सत्यपि तत्र अकथितञ्च इत्यस्य सूत्रस्य प्रवृत्तिः शक्या इति भावः। समीचीनं। यथा उदाहरणं पश्यन्तु, बलिं भिक्षते वसुधां, भिक्षधातुः तत्र नास्ति, परन्तु या च धातोः यः अर्थः सः धातुः अस्यापि भवति। अतः अयमपि धातुः द्विकर्मकः भवति। अग्रे पश्यन्तु मूले, माणवकं धर्मं भाषते अभिधत्ते वक्ति। एवं खलु, माणवकं धर्मं भाषते, तत्र ब्रूधातु ब्रूय व्यक्तायां वाचि,
एवं भाषव्यक्तायां वाचि अभिउपसर्गपूर्वकड़ुधायधारणपोषणयोः इत्यपि व्यक्तायां वाचि इति अर्थं वहति। अयमर्थः तस्य भवति। वक्ति वचपरिभाषणे अस्यापि स एव अर्थः, व्यक्तायां वाचि नाम परिभाषणविशेषः। अतः एतेषां धातूनां योगे अपि तत्र पश्यन्तु, माणवकः सम्प्रदानरूपः कर्मत्वं सम्पद्यते। गत उदाहरणे च तत्र बलिः अपादानरूपः कर्मत्वं प्राप्नोति अविवक्ष्यते सति, एवं खलु इत्यस्ति। अतः समग्रेऽपि धातुपाठे एते ये षोडशधातवः कारिकायां परिगणिताः, एतैः यदि अर्थसाम्यं वर्तते धातुभिः सह, तर्हि तेऽपि धातवः अत्र द्विकर्मकधातुरूपेण नूनमेव ग्राह्या, येन अन्येषामपि उदाहरणानां सिद्धिः जायेत। समीचीनम्। ततः तत्र अग्रे भवति प्रत्युदाहरणमेकमस्ति, तदपि पश्यामः। ततः परं व्याख्यायां प्रविशामः। कारकं किं माणवकस्य पितरं पन्थानं पृच्छति। अत्र प्रच्छधातुः अस्ति, द्विकर्मकः वर्तते। पिता गौणं कर्म, अतः तस्य कर्मत्वं सम्पद्यते। क्षन्तव्यं, सत्यं, पिता गौणकर्म नाम अपादानरूपः। पन्थाः प्रधानं कर्म, अकथितं च इत्यनेन पितुः अपादानत्वस्य अविवक्षायाम् अत्र कर्मत्वं भवति, एवं खलु। किञ्च तत्र माणवकस्य अत्र सम्बन्धः वर्तते। सम्बन्धस्य तु कारकत्वं न भवति इति पूर्वं प्रतिपादितं व्याख्यादिषु। कारकाणि षडेव, सम्बन्धः कारकभूतः न भवति, एवं खलु। अतः तत्र सूत्रार्थकरणवेलायां किमुक्तम्? अपादानादिविशेषैः अविवक्षितं कारकम्। अतः अत्र सम्बन्धः कारकं नास्ति इति कृत्वा तस्य अविवक्षा कृता चेदपि तस्य कर्मत्वं न भवति। तस्य अविवक्षा कर्तुमेव न शक्यते, अविवक्षा दुष्टा अस्ति, सा सम्बन्धत्वेन एव तेन तत्र स्थातव्यम्, एवं खलु इति अस्ति विषयः। अधुना व्याख्यानम् अनुसरामः, किं कथयति पश्यामः। कैयटादिभिः तथा व्याख्यातत्वादिति भावः। तर्हि भाष्यवचनं नेदं कैयटादिभिः तथा व्याख्यातं वर्तते। कथयति तथा च एतदर्थकधात्वन्तरसंयोगेऽपि द्विकर्मकत्वं लभ्यते, एवं खलु। कथयति वस्तुतस्तु भाष्ये याचिरुधीत्युदाहृतश्लोकद्वयपरिगणिताः दुहि याचि रुधि प्रच्छि भिक्षि ची ब्रूञ् शासयः इति इष्टावेव धातवो द्विकर्मकाः। एते एव तत्र द्विकर्मकाः परिगणिताः, न तु पचिदण्डि जिप्रभृतयः तद्बहिर्भूताः अपि। ये दुह्याच पचदण्ड इत्यत्र दीक्षितेन कारिकायां परिगणिताः, ते भाष्ये न परिगणिताः वर्तन्ते। तदेति अर्थनिबन्धनेयं संज्ञा इत्यपि न युक्तं। कुतः? भाष्ये अदर्शनात्, नाम भाष्ये तथा नोक्तं। भाष्ये याचिग्रहणेन एव सिद्धे भिक्षिग्रहणवैयर्थ्याच्च इति, एवं खलु। पश्यन्तु, भाष्यस्य श्लोकवार्तिकं पश्यन्तु। दुहि याचि रुधि प्रच्छि भिक्षि, पश्यन्तु, याचि अपि अस्ति भिक्षि अपि अस्ति। अतः
अत्रापि खण्डनं प्रचलति। एवं खलु प्रायः निश्चयेन नागेशेन कृतं खण्डनं। भिक्षिग्रहणवैर यदि याचधातोः धातुना भिक्षधातोः अपि ग्रहणं भवति स्म तर्हि भिक्षधातुः पृथक्तया कुतः ग्राह्यः? एवं खलु। अतः भाष्यसम्मतः अयं विचारः नास्ति भोः इति। एवं खलु। पश्यामः अग्रे किं कथयति इतोपि। नन्वेवं सति अहमपि इदमचोद्यं चोद्ये इति तद्राजस्य बहुश्रुतेनैव स्त्रियाम् इति सूत्रभाष्यविरोधः। एवम् अहमपि इदम् अचोद्यं चोद्ये इति तत्र कश्चन प्रयोगः कृतः वर्तते। तदेव कथयति तत्र चुदधातुः चौरादिकः प्रच्छपर्यायः। एवं खलु। कर्मणि लट्। एवं खलु। उत्तमपुरुषैकवचनं क्व चोद्ये इति। एवं खलु। कर्मणि लट् वर्तते तत्र। कथयति अप्रष्टव्यम् अहं पृच्छे। अप्रष्टव्यम् अहं पृच्छे इत्यर्थः। अहमपि इदम् अचोद्यं चोद्ये इत्यस्य अयमर्थः भवति। कथयति अत्र चुदेर्द्विकर्मकत्वदर्शनात् अर्थनिबन्धनेयं संज्ञा इति विज्ञायते इति चेत् न। पूर्वक्षिणः स्वकीयः पक्षः दत्तः, स्वकीयः विचारः प्रदत्तः भाष्यादेव इति चेत् तथापि न। कुतः न? कथयति तावता चुदधातोः अपि द्विकर्मकत्वलाभे अपि तद् अन्येषां द्विकर्मकत्वे मानाभावः। नाम तस्य द्विकर्मकत्वं भाष्यप्रामाण्येन लब्धं चेत् अन्येषामपि भवति इत्यत्र मानं नास्ति, प्रमाणं नास्ति इति भावः। कथयति अतएव कर्तुरीप्सितमं कर्म इति सूत्रभाष्ये द्व्यर्थः पचिः तण्डुलान् पचतीति तण्डुलान् विक्लेदयन् ओदनं निवर्तयति इति गम्यते। नाम तत्रत्यः प्रयोगः अतएव सङ्गच्छते। कथयति तण्डुलान् ओदनं पचति इति तण्डुलविकारम् ओदनं निर्वर्तयति इति गम्यते। ओदनं पचति ओदनार्थान् तण्डुलान् विक्लेदयति इति गम्यते इति उदाहृतम्। कर्तुरीप्सिततमम् इत्येव तण्डुलानाम् अपि कर्मत्वम् इति पचेः तदुदाहरणत्वम् अनुपपन्नमेव। तर्हि तत् उदाहरणत्वमेव न सम्भवेत् खलु इति कथयति। तस्मात् भाष्यपरिगणितबहिर्भूतधातूनाम् अन्तर्भावितण्यर्थकत्वे एव द्विकर्मकत्वम् इति शब्देन्दुशेखरे स्थितम्। एवं खलु। अन्यथा द्विकर्मकत्वं नास्ति इति सर्वोपि शेखरस्य विचारः अत्र व्याख्यात्रा उपस्थापितः। इतोपि विस्तरेण ज्ञानाय शेखरग्रन्थः आश्रयणीयः भवतु। नाम नागेशेन द्विकर्मकत्वम् अङ्गीकृतं वर्तते, परन्तु अन्तर्भावितण्यर्थत्वे सत्येव द्विकर्मकत्वम् अङ्गीकृतमस्ति, नान्यथा। नाम ण्यन्ताः ते धातवः न दृश्यन्ते, णिच् प्रत्ययः न भवति तत्र, परन्तु ण्यर्थः तत्र अन्तर्भाव्यते। तादृशाः एव अन्ये धातवः तत्र ग्राह्याः इति दीक्षितस्य अत्र खण्डनमपि वर्तते। वस्तुतः भाष्यसिद्धान्तः कः इति सिद्धान्तोपस्थापनत्वमपि वर्तते। सम्यक् भवतु। नाम इदानीम् अग्रे अत्र किञ्चन वार्तिकं वर्तते। तद्वार्तिकविषये अस्माभिः पठनीयं वर्तते। तस्य वार्तिकस्य उदाहरणानि अर्थः उदाहरणानि च आदौ अस्माभिः ज्ञेयानि। ततः परमेव तत्रापि अस्ति विचारः। उद्ग्रन्थस्थमादाय अपि विचाराः सन्ति। वार्तिकमिदं भाष्यसम्मतमस्ति वा न वा इत्यपि सर्वोऽपि विचारः करिष्यते अग्रे। आम् कथयति अकर्मकधातुभिरिति नैव तद् ननु इति अवतरणिका आदौ पठनीया अस्ति अस्माभिः। तत्र कथयन्नस्ति ननु कुरून् स्वपिति देवदत्तः इति किञ्चन वाक्यम्। एवं खलु। भवन्तः वाक्यं श्रुत्वा एव कदाचित् वदेयुः भोः
इदं वाक्यं तु साधु नास्ति। कुरुषु स्वपिति नाम कुरुदेशे शयनं करोति इति अर्थः अस्य वर्तते, परन्तु कुरून् इति द्वितीया कथं भोः, एवं खलु कथयति कुरून् स्वपिति देवदत्तः मासम् आसते इत्यादौ मासम् आस्ते इत्यस्ति। अर्थात् मासं यावत् तिष्ठति इति भावः। कथयति इत्यादिषु कुर्वादेः अनुद्देश्यत्वात् कर्तुरीप्सितं कर्म इति कर्मत्वं न सम्भवति। कर्तुरेव स्वापादिक्रियाश्रयत्वात् कर्ता यः वर्तते तस्य एव स्वापादिक्रियायाः आश्रयत्वं भवति। कर्म यद् वर्तते तस्य स्वापादिक्रियाश्रयत्वं न भवति। आहत्य अत्र किं विवक्षितं सरलतया भाषया कथयामि यदि स्वपधातुः आसधातुः अकर्मकः खलु, अकर्मकत्वे सति कथं कुरून् स्वपिति मासम् आस्ते इति अत्र उच्यते। अनुद्देश्यत्वात् न वा, नाम अत्र तद् कर्तुः क्रियया आप्तुम् इष्टतमं किमपि नास्ति खलु। देवदत्तः स्वपिति, देवदत्तः स्वापक्रियामाध्यमेन कुरूणाम् अथवा कुरुदेशस्य सम्प्राप्तिं कर्तुम् इच्छति इति अस्ति वा, नास्ति। तेन तु शयनं कर्तव्यं, निद्रायाः प्राप्तिः कर्तव्या। एवम् मासम् आस्ते कथम्, उपवेशनक्रिया किं मासे सम्भवति वा, न खलु। अथवा तत्र कर्मत्वं कथं भवति इति असङ्गतिः जायमाना अस्ति। नाम वाक्यं कथम् इदं भवेत् इति मनसि जायते खलु। तदेव कथयति कर्तुः स्वापादिक्रियाश्रयत्वात्, नाम तदेव नाम सरलतया यदि कथनीयम्, अकर्मकधातुद्वयम् अत्र वर्तते, तद्योगे कुरून् मासम् इति कथं कर्म दृश्यमानं वर्तते, अपि च कथं तत्र कुरून् स्वपिति अर्थात् कुरुषु स्वपिति इत्यर्थः, मासम् आस्ते अर्थात् तत्र मासात्मककालं यावत् तिष्ठति इति अर्थः यः लभ्यते सः अर्थः कथम् इति पूर्वपक्षः। अपि च कथयति तथा युक्तम् इत्यपि न कर्मत्वं, तथा युक्तं चानीप्सितं तेनापि अत्र कर्मत्वं न सम्भवति। यतोहि तत्र ईप्सित अनीप्सितभेदः, अन्या तु सर्वापि प्रक्रिया समानैव अस्ति, तत्र क्रिया आप्तुम् इत्यादिकं सर्वं। वा न वा। अतः तत्र वार्तिकम् उच्यते। वार्तिकमस्ति एवं, कथम् अकर्मकधातुभिर्योगे देशः कालो भावो गन्तव्योऽध्वा च कर्मसंज्ञक इति वाच्यम् इति अस्ति। समीचीनम्। अतः अस्य वार्तिकस्य अर्थः अधुना अस्माभिः द्रष्टव्यः वर्तते। सरलतया आदौ अर्थः कथयिष्यते, ततः परं व्याख्यायां प्रवेक्ष्यते। अकर्मकधातवः यथा स्वप्, आस्, हस् इत्यादयः ये वर्तन्ते, तेषां धातूनां योगे तत्र देशः अस्ति वा, समयः अस्ति वा, भावः अस्ति वा, अथवा गन्तव्यः मार्गः यदि अस्ति वा, तद्वाचकाः सन्ति ये शब्दाः। एवं खलु। तेषाम् अपादानादिकारकत्वेन अविवक्षायां कर्मत्वं भवति। एवं रीत्या कथनीयम्। एवं खलु। व्याख्यातापि अत्र कथयेत्। वस्तुतः सूत्रं
वार्तिकं यदस्ति वार्तिकं दृष्ट्वा एव अत्र सूत्रार्थः स्पष्टः भवति खलु। अकर्मकधातुभिर्योगे देशः कालः भावः गन्तव्यः अध्वा नाम देशवाचकशब्दः कालवाचकशब्दः भाववाचकशब्दः गन्तव्यः अध्वा नाम मार्गः, तादृशमार्गवाचकः शब्दः च यः भवति तस्यापि कर्मसंज्ञा भवति, कर्मत्वं तस्य भवति इति भावः। इति सामान्येन अर्थः उक्तः। विशेषस्तु उदाहरणेषु अत्र स्फुटीभविष्यति। एवं खलु। अतः कथयति तत्र व्याख्याता कुरुपञ्चाल अवन्त्यादिपरः अत्र देशशब्दः न तु ग्रामादिरपि। एवं खलु। ग्रामसमूहात्मक कुरुपञ्चाल अवन्त्यादि नाम ग्रामसमूहः कुरुः इति देशः, ग्रामसमूहः पञ्चाल इति देशः, सः कः अवन्तिः इत्यादि इत्यादि परः अत्र देशशब्दः विवक्षितः वर्तते, न तु ग्रामादिरपि। नाम सामान्यतया यः कोऽपि ग्रामः देशशब्देन अत्र न विवक्ष्यते। देशशब्देन स्थानं केवलं यत्किमपि यत् कीदृशम् अपि स्थानम् अत्र विवक्षितम् इति केचन प्रतिपादयन्ति। अत्र कथयति तेन ग्रामे स्वपिति इत्यत्र न द्वितीया, नाम अत्र ग्रामं स्वपिति इति वक्तुं न शक्नुमः। कथयति अत्र च अधिशींस्थासाङ्कर्म इति लिङ्गम्। तत् नाम एतादृश अर्थस्वीकारे तद् अत्र लिङ्गं भवति। कथयति अन्यथा अधिशेते अधितिष्ठति अध्यास्ते वा वैकुण्ठं हरिः इत्यत्रापि अनेन एव कर्मत्वसिद्धेः तद्वैयर्थ्यं स्पष्टमेव। एवं खलु। नाम तेनैव सिद्ध्यति खलु, अतः तस्य सूत्रस्य वैयर्थ्यं भवेत्। परन्तु वार्तिकं तु पश्चात् सूत्रमादौ वर्तते, अतः इदं कथनं न युज्येत इति चिन्तयामि। मुनित्रयवचने अथवा मुनित्रये अभेददृष्टिः एकः एव व्याकरणात्मा मुनित्रयरूपेण उपदेशं यच्छन्नस्ति इति एतादृशी अभेददृष्टिः यदि, तर्हि तु तत्र अस्माभिः वक्तुं शक्यते, नाम वार्तिकम् अस्ति अतः सूत्रं व्यर्थं, परन्तु तथा नास्ति। तथापि तत्र वार्तिकस्यापि समानरूपेण प्रामाण्यं यदि तत्र तु अस्ति एव, उच्यते अपि नव्यैः विशिष्य किं यथोत्तरं मुनीनां प्रामाण्यम्। अतः प्रकृते देशशब्दात् ग्रामादिः न, परन्तु ग्रामसमूहात्मक कुरुपञ्चाल अवन्त्यादिपरः अत्र देशः ग्राह्यः। ग्रामसमूहः यथा कुरु, यथा पञ्चाल, यथा अवन्तिः, तादृशाः एव अत्र देशशब्दत्वेन ग्राह्याः इति कथयति। इति प्रतिपाद्य ततः उदाहरति किं कुरून् स्वपितीति। कः? देवदत्तः। देवदत्तादिः कर्ता अध्याहार्यः, अतः कथयति देवदत्त इति शेषः ष्वप् धातोः स्वपिति लटि प्रथमपुरुषे एकवचने क्रियापदं भवति। एवं खलु। कथयति अग्रे कुरुषु निद्रां करोति इत्यर्थः। एवं खलु। कथयति देवदत्तात्तु न तृतीया, तिङ अभिहितत्वादिति भावः। नाम तिङ अभिहितः नाम कर्तृलकारः खलु अत्र स्वपिति। कः स्वपिति? देवदत्तः स्वपिति। कर्तृलकारः अस्ति इति कृत्वा कर्ता उक्तः भवति। उक्ते कर्तरि तु प्रथमैव भवति। अतः अत्र कर्तृकरणयोस्तृतीयात्यनेन तृतीया तु न शङ्क्या, तच्च सूत्रमग्रे पठिष्यते। तेन अनुक्ते कर्तरि तृतीया भवति, अनुक्ते करणे च तृतीया भवति, तदग्रे पठिष्यते। एवं खलु। कथयति कुर्वादिशब्दाः जनपदविशेषेषु स्वाभावान् नित्यबहुवचनान्ताः।
एवं खलु अस्मिन् विषये जनपदे लुप् इत्यादि पठनसमये तद्धितेषु विस्तरेण चर्चा करिष्यते सद्यः अत एव लाघवेन कथयन्नस्ति नाम स्वभावात् नित्यबहुवचनं नाम नित्यबहुवचनान्तेव प्रयुज्यन्ते इति भावः सम्यक् तर्हि देशवाचकशब्दः कर्मसंज्ञकः कर्मसंज्ञकः भवति तत्र धातोः योगे तस्य उदाहरणं कुरून् स्वपिति इति दृष्टं समीचीनम् अधुना तत्र कालः इत्युक्तं खलु तस्य उदाहरणं मासमास्ते मूले प्रदत्तमस्ति खलु मासम् आस्ते कथयति मासस्य अधिकरणसंज्ञां बाधित्वा कर्मत्वं मासे आस्ते उपवेष्टुमेव मासात्मकं कालं स्वीकरोति इति भावः अतः तदेव अधिकरणसंज्ञां बाधित्वा नाम अधिकरणसंज्ञां प्राप्ता भवति तस्याः बाधं कृत्वा एतेन वार्तिकेन अत्र कर्मत्वं विधीयते खलु देशः कालः अग्रे भावः अस्ति खलु तस्य उदाहरणं दीयते गोदोहं मूलं पश्यन्तु गोदोहम् आस्ते अर्थात् गोः दोहनसमयः यावान् वर्तते तावत् पर्यन्तं तिष्ठति इति भावः सम्यक् आस् धातुः अकर्मकः भवति वयं जानीमः यदि कर्मणः तत्र योग्यता नास्ति तर्हि कथयति दोहनं दोहः भावे घञ् एवं खलु कथयति भावः धात्वर्थः कोऽर्थः मूले भावः इत्युक्तं खलु धातोः अर्थः केवलः भावः कथयति गोदोहनकालोऽत्र विवक्षितः एवं खलु गोदोहम् इत्येतस्य कर्मत्वं भवति कथयति अग्रे न च इह कालत्वादेव सिद्धिशङ्क्या तथा न शङ्कनीयम् अहोरात्रसमूहस्य मासादेः एव तत्र ग्रहणात् नाम कालशब्देन अत्र अहोरात्रसमूहः मासरूपः एव तत्र विवक्षितः वर्तते यत्र तु गोदोहनपरिमितः एव कालः अस्ति तत्र तु सः कालः तु कालशब्देन न विवक्षितः अतः तत्र भावार्थे तत्र अन्तर्भावः कार्यः अतः गोदोहम् आस्ते इति तत्र भावत्वस्य उदाहरणं भाववाचकस्य तत्र शब्दस्य कर्मत्वस्य उदाहरणमत्र उच्यते एवं खलु इति कश्चन भेदः अत्र उच्यमानः वर्तते विशेषस्तु चिन्तनीयः अथवा अग्रे उच्येत कदाचित् अग्रे कथयति आम् गन्तव्यत्वेन अध्वनः विशेषितत्वात् एवं खलु नाम अध्ववाचकः शब्दः अपेक्षितः तस्य कर्मत्वं वक्ष्यते यथा क्रोशम् आस्ते इत्यत्र क्रोशशब्दः अध्ववाचकः परन्तु तत्र विशेषणमेकं दत्तं किं गन्तव्यत्वेन नाम गन्तव्यः अध्वा नाम सः अध्वा गन्तव्यः भवेत् कथयति गन्तव्यत्वेन अध्वनः विशेषितत्वात् नियतपरिमाणः क्रोशादिरेव गृह्यते एवं खलु सामान्यतया यत्र परिमाणविवक्षैव न भवति अथवा निश्चितः प्रमाणः नियतपरिमाणं यत्र न भवति तादृशः अध्वा अत्र न गृह्यते क्रोशम् इति कथयामः चेत् कश्चन परिमाणविशेषः तत्र स्फुटः भवति यथा अद्यतनकाले किलोमीटर् मील् इत्यादि वदन्ति तथा अतः तादृश अध्ववाचकशब्दः क्रोशादिरेव अत्र ग्राह्यः इति भावः कथयति गन्तव्यत्वविशेषणात् अध्वन्यास्ते इत्यत्र न भवति नाम अध्वनि आस्ते
इति न भवति। परन्तु अध्ववाचकशब्दः क्रोशादिः स एव अत्र ग्राह्यः। अतः क्रोशम् आस्ते इत्यपि अत्र उच्यते। समीचीनम् इति अस्ति कश्चन विशेषः। इतः अग्रे अत्र केचन विशेषाः सन्ति, उद्ग्रन्थस्थाः अपि केचन विचाराः अत्र उच्यमानाः सन्ति। तांश्च विचारान् पठन्तः वयम् अग्रिमे पाठे अग्रे सरिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे 9मः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।